श्री जगदम्बायै नमः। अथ एकविंशोऽध्यायः। व्यास उवाच शृणु राजन् प्रवक्ष्यामि देव्याः चरितमुत्तमं सुखदं सर्वजन्तूनां सर्वपापप्रणाशनं। यदा शुम्भः निशुम्भश्च भ्रातरौ बलवत्तरौ बभूवतुः महावीरौ अवध्यौ पुरुषैः किल। बहुसेनावृतौ शूरौ देवानां दुःखदौ सदा दुराचारो मदोत्सिक्तौ बहु दानवसंयुतौ हतौ अम्बिकाया तौ तु सङ्ग्रामे अतीव दारुणे। देवानां च हितार्थाय सर्वैः परिचरैः सह चण्डमुण्डौ महाबाहु रक्तबीजः अतिदारुणः धूम्रलोचन नामा च निगताः ते रणाङ्गने। तन्निहत्य सुराणां सा जहार भयमुत्तमं सुता सम्भूजिता देवैः गिरौ हेमाचले शुभे। राजोवाच कौ एतौ असुरौ आधौ कथं तौ बलिनाम्बरौ केन संस्थापितौ च इह स्त्रीवध्यत्वं कुतो गतौ। तपसा वरदानेन कस्य जातौ महाबलौ कथं च निहतौ सर्वं कथयस्व सविस्तरं। व्यास उवाच शृणु राजन् कथां दिव्यां सर्वपापप्रणाशिनीं देव्याः चरितसंयुक्तां सर्वार्थफलदां शुभां। पुरा शुम्भनिशुम्भौ द्वौ असुरौ भूमिमण्डले पातालतश्च सम्प्राप्तौ भ्रातरौ शुम्भदर्शनौ। तौ प्राप्त यौवनौ चैव चेरतुः तप उत्तमम् अन्न उदकं परित्यज्य पुष्करे लोकपावने वर्षाणाम् अयुतं यावत् योगविद्यापरायणौ एकत्र एव आसनं कृत्वा ते पाते परमं तपः। तयोः तुष्टः अभवत् ब्रह्मा सर्वलोकपितामहः। तत्र आगतश्च भगवान् आरुह्य वरटापतिं। तौ उभौ च जगत्सृष्टा दृष्ट्वा ध्यानपरौ स्थितौ उत्तिष्ठतं महाभागौ तुष्टौ अहं तपसा किल। वाञ्छितं वां वरं कामं ददामि ब्रुवतामिह कामदो अहं समायातः दृष्ट्वा वां तपसः बलं। व्यास उवाच इति श्रुत्वा वचस्तस्य प्रबुद्धौ तौ समाहितौ प्रदक्षिणक्रियां कृत्वा प्रणामं चक्रतुः तदा दण्डवत् प्रणिपातं च कृत्वा तौ दुर्बल आकृति ऊचतुः मधुरां वाचं दीनौ गदया गिरा देवदेव दया सिन्धो भक्तानाम् अभयप्रद अमरत्वं च नौ ब्रह्मन् देहि तुष्टो असि चेत् विभो। मरणात् अपरं किञ्चित् भयं नास्ति धरातले तस्मात् भयात् च सन्त्रस्तौ युष्माकं शरणं गतौ। त्राहि त्वं देवदेवेश जगत्कर्तः क्षमानिधे परिस्फोटय विश्वात्मन् सद्यः मरणजं भयम्। ब्रह्मा उवाच किमिदं प्रार्थनीयं वः विपरीतं तु सर्वथा अधेयं सर्वथा सर्वैः सर्वेभ्यः भुवनत्रये जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च मर्यादा विहिता लोके पूर्वं विश्वकृता किल। मर्तव्यं सर्वथा सर्वैः प्राणिभिः न अत्र संशयः। अन्यं प्रार्थयतं कामं ददामि यच्च वाञ्छितं। व्यास उवाच तद् आकर्ण्य वचस्तस्य सुविस्मृश्य च दानवो ऊचतुः प्रणिपत्य अथ ब्रह्माणं पुरतस्थितं पुरुषैः अमर आद्यैश्च मानवैः मृगपक्षिभिः अवध्यत्वं कृपा सिन्धो देहि नौ वाञ्छितं वरं। नारी बलवती का अस्ति यो नौ नाशं करिष्यति न बिभीवः स्त्रियः कामं त्रैलोक्ये चराचरे। अवध्यो भ्रातरौ स्यातां नरेभ्यः पङ्कज उद्भव भयं न स्त्रीजनेभ्यश्च स्वभावात् अबला हि सा। व्यास उवाच इति श्रुत्वा तयोः वाक्यं प्रददौ वाञ्छितं वरं। ब्रह्मा प्रसन्नमनसा जगाम अथ स्वम् आलयं गते अथ भवने तस्मिन् दानवौ स्वगृहं गतौ भृगुं पुरोहितं कृत्वा चक्रतुः पूजनं तदा शुभे दिने सुनक्षत्रे जातरूपमयं शुभं कृत्वा सिंहासनं दिव्यं राज्यार्थं प्रददौ मुनिः। शुम्भाय ज्येष्ठभूताय ददौ राज्य आसनं शुभं सेवनार्थं तदा एव आशु सम्प्राप्ताः दानवोत्तमाः। चण्डमुण्डौ महावीरौ भ्रातरौ बलदर्पितौ सम्प्राप्तौ सैन्यसंयुक्तौ रथबाजी गज अन्वितौ। धूम्रलोचन नामा च तद्रूपश्चण्डविक्रमः। शुम्भश्च भूपतिं श्रुत्वा तदा अगात् बलसंयुतः। रक्तबीजः तथा शूरः वरदानबलादिकः अक्षौहिणीभ्यां संयुक्तः तत्र एव आगत्य सङ्गतः। तस्य एकं कारणं राजन् सङ्ग्रामे युध्यतः सदा देहात् रुधिरसम्पातः तस्य शस्त्र आहतस्य च जायते च यदा भूमौ उत्पद्यन्ते हि अनेकशः तादृशाः पुरुषाः क्रूराः बहवः शस्त्रपाणयः।
सम्भवन्ति तद् आकाराः तद्रूपाः तत्पराक्रमाः युद्धं पुनः ते कुर्वन्ति पुरुषाः रक्तसम्भवाः अतः सोऽपि महावीर्यः सङ्ग्रामे अतीव दुर्जयः अवध्यः सर्वभूतानां रक्तबीजः महासुरः अन्ये च बहवः शूराः चतुरङ्गसमन्विताः शुम्भं च नृपतिं मत्वा बभूवुः तस्य सेवकाः असङ्ख्याताः तदा जाता सेना शुम्भनिशुम्भयोः पृथिव्याः सकलं राज्यं गृहीतं बलवत्तया सेनायोगं तदा कृत्वा निशुम्भः परवीरः जगामतरसा स्वर्गे शचीपति जयाय च चकार असौ महायुद्धं लोकपालैः समन्ततः वृत्रः वज्रपातेन ताडयामास वक्षसि स वज्र अभिगतः भूमौ पपात दानव अनुजः भग्नं बलं तदा तस्य निशुम्भस्य महात्मनः भ्रातरं मूर्छितं श्रुत्वा शुम्भः परबल अर्दनः तत्र आगत्य सुरान् सर्वान् ताडयामास सायकैः कृतं युद्धं महत्तेन शुम्भेन अक्लिष्टकर्मणा निर्जिताः तु सुराः सर्वे स इन्द्राः पालाश्च सर्वशः ऐन्द्रं पदं तदा तेन गृहीतं बलवत्तया कल्पपादपसंयुक्तं कामधेनु समन्वितं त्रैलोक्यं यज्ञभागाः च हृताः तेन महात्मना नन्दनं च वनं प्राप्य मुदितः अभूत् महासुरः सुधायाश्चैव पानेन सुखम् आप महासुरः कुबेरं स च निर्जित्य तस्य राज्यं चकारः अधिकारं तदा भानोः शशिनश्च चकारः यमं चैव विनिर्जित्य जग्राह तत्पदं तदा वरुणस्य तदा राज्यं चकार वह्निकर्म च वायोः कार्यं निशुम्भश्च चकार स्वबल अन्वितः ततो देवाः विनिर्धूताः हृतराजाः हृतश्रियः संत्यज्य नन्दनं सर्वे निर्ययुः गिरिगह्वरे हृत अधिकाराः ते सर्वे बभ्रमुः विजने वने निरालम्बाः निराधाराः निस्तेजस्काः निरायुधाः विचेरुः अमराः सर्वे पर्वतानां गुहासु च उद्यानेषु च शून्येषु नदीनां गह्वरेषु च न प्रापुः ते सुखं क्वापि स्थानभ्रष्टाः विचेतसः लोकपालाः महाराज दैवाधीनं सुखं किल बलवन्तः महाभागाः बहुज्ञा धनसंयुताः काले दुःखं तदा दैन्यम् आप्नुवन्ति नराधिप चित्रम् एतत् महाराज कालस्य एव विचेष्टितं यः करोति नरं तावद् राजानं भिक्षुकं ततः दातारं याचकं चैव बलवन्तं तदा अबलं पंडितं विकलं कामं शूरं च अतीव कातरं मकानां च शतं कृत्वा प्राप्य इन्द्र आसनमुत्तमं पुनः दुःखं परं प्राप्तं कालस्य गतिरीदृशी कालः करोति धर्मिष्ठं पुरुषं ज्ञानसंयुतं तमेव अतीव पापिष्टं ज्ञानलेशविवर्जितं न विस्मयो अत्र कर्तव्यः सर्वदा कालचेष्टिते ब्रह्म विष्णुहरादीनाम् अपि ईदृक् कष्टचेष्टितं विष्णुः जननम् आप्नोति सूकरादिषु योनिषु हरः कपाली सञ्जातः कालेन एव बलियसा इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां पंचमस्कन्धे शुम्भ निशुम्भद्वारा स्वर्गविजयवर्णनं नाम एकविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ द्वाविंशोऽध्यायः। व्यास उवाच पराजिताः सुरा सर्वे राज्यं शुम्भशशासः एवं वर्षसहस्रं तु जगाम नृपसत्तम भ्रष्टराज्याः ततो देवाः चिन्तामापुः सुदुस्तरां गुरुं दुःखातुराः ते तु पप्रच्छ इदम् आदृताः किं कर्तव्यं गुरो ब्रूहि सर्वज्ञः त्वं महामुनिः उपायो अस्ति महाभाग दुःखस्य विनिवृत्तये उपचारा परा नूनं वेदमन्त्राः सहस्रशः वाञ्छितार्थकराः नूनं सूत्रैः संलक्षिताः किल इष्टयोः विविधाः प्रोक्ताः सर्वकामफलप्रदाः ताः कुरुष्व मुने नूनं त्वं जानासि च तत्क्रियाः विधिः शत्रुविनाशाय यथा उद्दिष्टः सदा आगमे तम कुरुष्व अद्य विधिवत् यथा नः दुःखसंक्षयः भवेद अंगिरस अद्य एव तथा त्वं कर्तुमर्हसि दानवानां विनाशाय अभिचारं यथामति। बृहस्पतिरुवाच सर्वे मंत्राश्च वेदोक्ताः दैवादीन फलाश्चते न स्वतन्त्राः सुरादीश तथा एकान्तफलप्रदाः मंत्राणां देवताः यूयं ते तु दुःख एकभाजनं जाताः स्म कालयोगेन किं करोमि प्रसादनम् इन्द्र अग्निवरुणादीनां यजनं यज्ञकर्मसु ते यूयं विपदं प्राप्ताः करिष्यन्ति किम् इष्टयः अवश्यं
भावानां प्रतीकारः न विद्यते। उपायः तु कर्तव्यः इति शिष्ट अनुशासनम्। दैवं हि बलवत् केचित् प्रवदन्ति मनीषिणः, उपायवादिनः दैवं प्रवदन्ति निरर्थकं। दैवं च एव अपि उपायश्च द्वौ एव अभिमतौ नृणां। केवलं दैवमाश्रित्य न स्थातव्यं कदाचन। उपायः सर्वदा कार्यः विचार्य स्वधिया पुनः। तस्मात् ब्रवीमि वः सर्वान् संविचार्य पुनः पुनः। पुरा भगवती तुष्टा जगान महिषासुरं, युष्माभिः तु स्तुता देवी वरदानं ददौ। अत आपदं नाशयिष्यामि संस्मृता वा सदा एव हि। यदा यदा वः देवेशाः आपदः दैवसम्भवाः प्रभवन्ति तदा कामं स्मर्तव्या अहं सुरैः सदा। स्मृता अहं नाशयिष्यामि युष्माकं परमापदः। तस्मात् हिमाचले गत्वा पर्वते सुमनोहरे आराधनं चण्डिकायाः कुरुध्वं प्रेमपूर्वकं। मायाबीजविधानज्ञाः पुरश्चरणे रताः। जानामि अहं योगबलात् प्रसन्ना सा भविष्यति। दुःखस्य अन्तः अद्य युष्माकं दृश्यते न अत्र संशयः। तस्मिन् शैले सदा देवी तिष्ठति इति मया श्रुतं। स्तुता सम्पूजिता सद्यः वाञ्छितार्थान् प्रदास्यते। निश्चयं परमं कृत्वा गच्छध्वं हव्यै हिमालयं। सुराः सर्वाणि कार्याणि सा वः कामं विधास्यति। व्यास उवाच इति तस्य वचः श्रुत्वा देवाः ते प्रययुः गिरिं हिमालयं। महाराज देवी ध्यानपरायणाः मायाबीजं हृदा नित्यं जपन्तः सर्व एव हि। नमश्चक्रुः महामायां भक्तानाम् अभयप्रदां। तुष्टुवुः स्तोत्रमन्त्रैश्च भक्त्या परमया युताः। नमो देवी विश्वेश्वरी प्राणनाथे। नमो देवी विश्वेश्वरि प्राणनाथे सदानन्दरूपे सुरानन्ददेते। नमो दानव अन्तःप्रदे मानवानाम् अनेक अर्थदे भक्तिगम्य स्वरूपे। न ते नाम संख्यां न ते रूपमीदृ तथा कोऽपि वेद आदिदेवस्वरूपे। त्वमेवासि सर्वेषु शक्तिस्वरूपा प्रजासृष्टिसंहारकाले सदैव। स्मृतिस्त्वं धृतिस्त्वं त्वमेवासि बुद्धिः जरा पुष्टितुष्टि धृतिकान्तिशान्ति। सुविद्या सुलक्ष्मीः गतिः कीर्तिमेधे त्वमेवासि विश्वस्य बीजं पुराणं। यदा यैः स्वरूपैः करोषीह कार्यं सुराणां च तेभ्यः नमामो अद्य शान्त्यै। क्षमायोगनिद्रा दया त्वं विवक्षा स्थिता सर्वभूतेषु शस्तैः स्वरूपैः। कृतं कार्यमादौ त्वया यत्सुराणां हतो असौ महारे मदान्धः हयारिः। दया ते सदा सर्वदेवेषु देवी प्रसिद्धा पुराणेषु वेदेषु गीता। किमत्र अस्ति चित्रं यदम्बासुतं स्वं मुदा पालयेत् पोषयेत् सम्यगेव। यतस्त्वं जनित्री सुराणां सखाया कुरुष्व एकचित्तेन कार्यं समग्रं। न वा ते गुणानां यत्तां स्वरूपं वयं देवि जानीमहे विश्ववन्द्ये। कृपापात्रमित्येव मत्वा ततास्मान् भयेभ्यः सदा पाहि पातुं समर्थे। विना बाणपातैः विना मुष्टिघातैः विना शूलखड्गैः विना शक्तिदण्डैः रिपून् हन्तुमेवासि शक्ता विनोदात्। तथापि इह लोक उपकाराय लीला इदं शाश्वतं नैव जानन्ति मूढाः। न कार्यं विना कारणं सम्भवेद्वा। वयं तर्कयामः अनुमानं प्रमाणं त्वमेवासि कर्ता अस्य विश्वस्य च इति। अजसृष्टिकर्ता मुकुन्दो अविता अयं हरः नाशकृत् वै पुराणे प्रसिद्धः। न किं त्वत्प्रसूताः त्रयः ते युगादौ त्वमेवासि सर्वस्य तेन एव माता। त्रिभिस्त्वं पुरा आराधिता देवी दत्ता त्वया शक्तिरुग्रा च तेभ्यः समग्रा। त्वया संयुतास्ते प्रकुर्वन्ति कामं जगत्पालन उत्पत्ति संहारमेव। ते किं न मनमन्दमतयः यतयः विमूढाः त्वां येन विश्वजननीं समुपाश्रयन्ति। विद्यां परां सकलकामफलप्रदां ताः मुक्तिप्रदां विबुधवृन्दसुवन्दित अङ्घ्रिं। ये वैष्णवाः पाशुपताश्च सौराः दम्बाः ते एव प्रतिभान्ति नूनं ध्यायन्ति न त्वां कमलां च
जलज्जां कान्तिं स्थितिं कीर्तिमतापि पुष्टिं हरिहरादिभिः अपि अथ सेविता त्वं इह देववरैः सुरैः तथा भुवि भजन्ति न ये अल्पधियः नराः जननी ते विधिना खलु वञ्चिताः जलदिजा पङ्कजरञ्जनं चतुरसेन करोति हरिः स्वयं त्रिनयनो अपि दरादरज अङ्घ्रिपं खजपराग निषेवण तत्परः किम् अपरस्य नरस्य कथानकैः तव पादाम्बुजं न भजन्ति के विगतरागगृहाश्च दयां क्षमां कृतधियः मुनयो अपि भजन्ति ते देवी त्वदङ्घ्रिभजने न जनारता ये संसारकूपपतिताः पतिता किल अमी ते कुष्ठगुल्मशिर आदियुताः भवन्ति दारिद्र्यदैन्यसहिताः रहिताः सुखभोगैः ये काष्ठभारवहने यवसौ अवहारे कार्ये भवन्ति निपुणाः धनदारहीनाः जानीमहे अल्पमतिभिः भवदङ्घ्रिसेवा पूर्वे भवे जननि तैः न कृता कदापि व्यास उवाच एवं स्तुता सुरैः सर्वैः अम्बिका करुणान्विता प्रादुर्बभूव तरसा रूप यौवनसंयुता दिव्य अम्बरधरा देवी दिव्यभूषणभूषिता दिव्यमाल्यसमायुक्ता दिव्यचन्दनचर्चिता जगन्मोहनलावण्या सर्वलक्षणलक्षिता अद्वितीयस्वरूपा सा देवानां दर्शनं गता जाह्नव्यां स्नातु कामा सा निर्गता गिरिगह्वरात् दिव्यस्वरूपधरा देवी विश्वमोहनमोहिनी देवान् स्तुतिपरान् आह मेघगम्भीरया गिरा प्रेमपूर्वं स्मितं कृत्वा कोकिल आमञ्जुवादिनी देवी उवाच भो सुरवराः का अत्र भवद्भिः स्तूयते भृशं किमर्थं ब्रूत वः कार्यं चिन्ताविष्टाः कृतः पुनः व्यास उवाच तत् श्रुत्वा भाषितं तस्याः मोहिताः रूपसम्पदा प्रेमपूर्वं हृद् उत्साहाः तामुचुः सुरसत्तमाः देवावूचुः देवी स्तुमः त्वां विश्वेशी प्रणताः स्म कृपार्णवे पाहि नः सर्वदुःखेभ्यः संविघ्नान् दैत्यतापितान् पुरा त्वया महादेवी निहत्य असुरकण्टकं मायुषं नः वरो दत्तः स्मर्तव्या अहं सदा आपदि स्मरणात् दैत्यजां पीडां नाशयिष्यामि असंशयं तेन त्वं संस्मृता देवी नूनम् अस्माभिः इति अपि अद्य शुम्भनिशुम्भौ द्वौ असुरौ दुकोरदर्शनौ उत्पन्नौ विघ्नकर्तारौ अकन्यौ पुरुषैः किल रक्तबीजश्च बलवान् चण्डमुण्डौ तथा असुरौ एतैः अन्यैश्च देवानां हतं राज्यं महाबलैः गतिः अन्या न च अस्माकं त्वमेव असि महाबले कुरु कार्यं सुराणां वै दुःखितानां सुमध्यमे देवाः त्वदङ्घ्रिभजने निरताः सदैव ते दानवैः अतिबलैः विपदं सुनीताः तान् देवी दुःखरहितान् कुरु भक्तियुक्तान् मातः त्वमेव शरणं भव दुःखितानां सकलभुवनरक्षा देवी कार्या त्वया अद्य स्वकृतम् इति विदित्वा विश्वमेतत् युगादौ जननी जगति पीडां दानवाः दर्पयुक्ताः स्वबलमदसमेताः ते प्रकुर्वन्ति मातः इति श्रीमद् देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां पञ्चमस्कन्धे देवकृतदेव्याराधनवर्णनं नाम 22 सर्वं जगदम्बार्पणमस्तु। अथ 23 व्यास उवाच एवं स्तुता तदा देवी दैवतैः शत्रुतापितैः स्वशरीरात् परं रूपं प्रादुर्भूतं चकारः पार्वत्याः तु शरीरात् वै निःसृता च अम्बिका यदा कौशिकी इति समस्तेषु तथा लोकेषु पठ्यते निःसृतायां तु तस्यां सा पार्वती तनुव्यत्ययात् कृष्णरूपा अथ संजाता कालिका सा प्रकीर्तिता
मशीवर्णा महाघोरा दैत्यानां भयवर्धिनी कालरात्रीति सा प्रोक्ता सर्वकामफलप्रदा अम्बिकायाः परं रूपं विरराजमनोहरं सर्वभूषणसंयुक्तं लावण्यगुणसंयुतं ततो अम्बिका तदा देवान् इत्युवाचः स्म सस्मिता तिष्ठन्तो निर्भया यूयं हनिष्यामि रिपूनिः कार्यं वः सर्वथा कार्यं विकरिष्यामि अहं रणे निशुम्बादीन् वदिष्यामि युष्माकं सुखहेतवे इत्युक्त्वा सा तदा देवी सिंहारूढा मदोत्कटा कालिकां पार्श्वतः कृत्वा जगाम नगरे रिपोः सा गत्वा उपवने तस्तव अम्बिका कालिकान्विता जगौ अथ कलं तत्र जगन्मोहनं श्रुत्वा तन्मधुरं गानं मोहं यीयुः खगाः मृगाः मुदं च परमां प्रापुः अमराः गगने स्थिताः तस्मिन् अवसरे तत्र दानवौ शुम्भसेवकौ चण्डमुण्ड अभिदौ घोरौ रममाणौ यदृच्छया आगतौ ददृशा ते तु तां तदा दिव्यरूपिणीम् अम्बिकां गानसंयुक्तां कालिकां पुरतस्थितां दृष्ट्वा तां दिव्यरूपां च दानवौ विस्मयान्वितौ जग्मुः तरसा पार्श्वं शुम्भस्य नृपसत्तम तौ गत्वा तं सम् आसीनं दैत्यानाम् अधिपं गृहे ऊचतुः मधुरां वाणीं प्रणम्य शिरसा नृपं राजन् हिमालयात् कामं कामिनी काममोहिनी सम्प्राप्ता सिंहमारूढा सर्वलक्षणसंयुता न ईदृशी देवलोके अस्ति न गन्धर्वपुरे तथा न दृष्टा न श्रुता क्वापि पृथिव्यां प्रमदोत्तमा गानं च तादृशं राजन् करोति जनरञ्जनं मृगाः तिष्ठन्ति तत्पार्श्वे मधुरस्वरमोहिताः ज्ञायतां कस्य पुत्री इयं किमर्थम् इगञ्ज आगता गृह्यतां राजशोर्दूल तव योग्या अस्ति कामिनी ज्ञात्वा आनय गृहे भार्यां कुरु कल्याणलोचनां निश्चितं न अस्ति संसारे नारी तु एवं विधा किल देवानां सर्वरत्नानि गृहीतानि त्वया नृप कस्मात् न इमां वरारोहां प्रगृह्णासि न नृपोत्तम इन्द्रस्य ऐरावतः श्रीमान् पारिजातः तर्हि तथा गृहीतः अश्वः सप्तमुखः त्वया नृप बलात् किल विमानं वैदसं दिव्यं मराळध्वजसंयुतं त्वया आथं रत्नभूतं तद्बलेन नृप च अद्भुतं कुबेरस्य निधिः पद्मः त्वया राजन् समाहृतः छत्रं जलपतेः शुभ्रं गृहीतं तत्त्वया बलात् पाशश्चापि निशुम्भेन भ्रात्रा तव नृपोत्तम गृहीतो अस्ति कटात् कामं वरुणस्य जितस्य च अम्लानपङ्कजां तुभ्यं मालां जलनिधिः ददौ भयात् तव महाराज रत्नानि विविधानि च मृत्योः शक्तिः यमस्य अपि दण्डः परमदारुणः त्वया जित्वा कृतः कामं किम् अन्यत् वर्णयते नृप कामधेनुः गृहीता अद्य वर्तते सागर उद्भवा मेनकाद्याः वशे राजन् तव तिष्ठन्ति च अप्सराः एवं सर्वाणि रत्नानि त्वया अत्थानि बलादपि कस्मात् न गृह्यते कान्तारत्नम् एषा वराङ्गना सर्वाणि ते गृहस्थानि रत्नानि विशदानि अथ अनया सम्भविष्यन्ति रत्नभूतानि भूपते त्रिषु लोकेषु दैतेन्द्र न ईदृशी वर्तते प्रिया तस्मात् ताम् आनय आशु त्वं कुरु भार्यां मनोहराम् व्यास उवाच इति श्रुत्वा तयोः वाक्यं मधुरं मधुराक्षरं प्रसन्नवदनः प्राह सुग्रीवं सन्निधौ स्थितं गच्छ सुग्रीवदूतस्त्वं कुरु कार्यं विचक्षण वक्तव्यं च तथा तत्र यथा अभ्येति कृशोदरी उपायैर्द्वौ प्रयोक्तव्यौ कान्तासु विचक्षणैः सामधाने इति प्राहुः शृङ्गाररसकोविदाः भेदे प्रयुज्यमाने अपि रसाभासस्तु जायते निग्रहे रसभङ्गः स्यात् तस्मात् तौ दूषितौ बुधैः सामधानमुखैः वाक्यैः श्लक्ष्णैः नर्मयुतैः तथा का न याति वशे दूत कामिनी कामपीडिता व्यास उवाच सुग्रीवस्तो वचः श्रुत्वा शुम्भोक्तं सुप्रियं पटु जगामतरसा तत्र यत्र आस्ते जगदम्बिका सः अपश्यत् सुमुखीं कान्तां सिंहस्य उपरि संस्थितां प्रणम्य मधुरं वाक्यम् उवाच जगदम्बिकां दूत उवाच वरो रोत्रिदश रातिः शुम्भः सर्वाङ्गसुन्दरः त्रैलोक्य अधिपतिः शूरः सर्वजित्
राजते नृपः तेन अहं प्रेषितः कामं त्वत्सकाशं महात्मना त्वद्रूपश्रवण आसक्तचित्तेन अतिविदूयता वचनं तस्य तन्वङ्गी शृणु प्रेम पुरस्सरं प्रणिपत्य यथा प्राह दैत्यानामधिपः त्वयि देवा मया जिताः सर्वे त्रैलोक्य अधिपतिः तु अहं यज्ञभागान् अहं कान्ते गृह्णामि इह स्थितः सदा हृतसाराः कृतानूनं द्यौः मया रत्नवर्जिता यानि रत्नानि देवानां तानि च आहृतवान् अहं भोक्ता अहं सर्वरत्नानां त्रिषु लोकेषु भामिनी वशानुगाः सुरा सर्वे मम दैत्याश्च मानवाः त्वद्गुणैः कर्णम् आगत्य प्रविश्य हृदयान्तरं त्वदधीनः कृतः कामं किं करोमि किम् त्वम् आज्ञापय रम्भोरो तत्करोमि वशानुगः दासो अहं तव चारु अङ्गी रक्ष मां कामबाणतः भज मां त्वं मरालाक्षि तव अधीनं स्मराकुलं त्रैलोक्यस्वामिनी भूत्वा भुङ्क्ष्व भोगान् अनुत्तमान् तव च आज्ञाकरः कान्ते भवामि मरण अवध्यो अस्मि वरारोहे सदैव असुरमानुषैः सदा सौभाग्यसंयुक्ता भविष्यसि वरानने यत्र ते रमते चित्तं तत्र क्रीडस्व सुन्दरी इति तस्य वचः चित्ते विमृश्य मदमन्तरे वक्तव्यं यद् भवेत् प्रेम्णा तद्ब्रूहि मधुरं वचः शुम्भाय चञ्चल अपाङ्गी तद्ब्रवीमि अहम् आशु वै व्यास उवाच तद्दूतवचनं श्रुत्वा स्मितं कृत्वा सुपेशलं तं प्राह मधुरां वाचं देवी देवार्थसाधिका देवी उवाच जानामि अहं निशुम्भं च शुम्भं च अतिबलं नृपं जेतारं सर्वदेवानां हन्तारं चैव विद्विषां राशिं सर्वगुणानां च भोक्तारं सर्वसम्पदां दातारं च अतिशूरं च सुन्दरं मन्मथ आकृतिं 32 लक्षणैः युक्तम् अवध्यं सुरमानुषैः ज्ञात्वा समागतास्मि अत्र द्रष्टुकामा महा असुरं रत्नं कनकम् आयाति स्वशोभा अधिकवृद्धये तत्र अहं स्वपतिं द्रष्टुं दूरादेव आगता अस्मि वै दृष्टा मया सुराः सर्वे मानवाः भुविमानदाः गन्धर्वाः राक्षसाश्च अन्ये ये च अतिप्रियदर्शनाः सर्वे शुम्भभयात् भीताः वेपमानाः विचेतसः श्रुत्वा शुम्भगुणान् अत्र प्राप्तास्मि अद्य दिदृक्षया गच्छ दूत महाभाग ब्रूहि शुम्भं महाबलं निर्जने श्लक्ष्णया वाचा वचनं वचनात् मम त्वां ज्ञात्वा बलिनां श्रेष्ठं सुन्दराणां च सुन्दरं दातारं गुणिनां शूरं सर्वविद्याविशारदं जेतारं सर्वदेवानां दक्षं च उग्रं कुलोत्तरं भोक्तारं सर्वरत्नानां स्व अधीनं स्वबल उन्नतं पतिकामा अस्मि अहं सत्यं तव योग्या नराधिप स्वेच्छया नगरे ते अत्र सम आयाता महामते मम अस्ति कारणं किञ्चित् विवाहे राक्षसोत्तम बालभावात् व्रतं किञ्चित् कृतं राजन् मया पुरा क्रीडन्त्या च वयस्याभिः सख एकान्ते यदृच्छया स्वदेह बलदर्पेण सखीनां पुरतः रखः समानबलः शूरः रणे मां जेष्यति स्फुटं तं वरिष्यामि अहं कामं ज्ञात्वा तस्य बलाबलं जगसुहो वचनं श्रुत्वा सख्यः विस्मितमानसाः किमेतया कृतं क्रूरं व्रतम् अद्भुतम् आशु वै तस्मात् त्वमपि राजेन्द्र ज्ञात्वा मे हि ईदृशं बलं जित्वा मां स्वबलेन अत्र वाञ्छितं कुरु च आत्मनः त्वं वा तव अनुजः भ्राता समेत्य समराङ्गणे जित्वा मां समरेण अत्र विवाहं कुरु सुन्दर इति श्रीमद्देवी भागवते महापुराणे 18 संहितायां पञ्चमस्कन्धे देव्या सुग्रीवदूताय स्वव्रतकथनं नाम 23 सर्वं जगदम्बार्पणमस्तु। अथ 24 व्यास उवाच देव्याः तद्वचनं श्रुत्वा स दूतः प्राह विस्मितः किं ब्रूषे रुचिर अपाङ्गी स्त्रीस्वभावात् हि साहसात् इन्द्राद्या निर्जिता येन देवाः दैत्याः तथा अपरे तं कथं समरे देवी जेतुमिच्छसि भामिनी त्रैलोक्ये तादृशः नास्ति यः शुम्भं समरे जयेत् का त्वं कमलपत्राक्षी तस्य अग्रे युधि साम्प्रतम् अविचार्य न वक्तव्यं वचनं क्वा अपि सुन्दरी बलं स्वपरयोः ज्ञात्वा वक्तव्यं समयोचितं त्रैलोक्य अधिपतिः शुम्भः तव रूपेण मोहितः
त्वां च प्रार्थयते राजा कुरु तस्य ईप्सितं प्रिये त्यक्त्वा मूर्खस्वभावं त्वं सम्मान्य वचनं मम भज शुम्भं निशुम्भं वा हितम् एतद्ब्रवीमि ते शृङ्गारः सर्वथा सर्वैः प्राणिभिः परयामुदा सेवनीयः बुद्धिमद्भिः नवानाम् उत्तमः यतः न आगमिष्यसि चेत् बाले संक्रुद्धः पृथिवीपतिः अन्यान् आज्ञाकरान् प्रेष्य बलात् नेष्यति साम्प्रतं केशेषु आकृष्यते नूनं दानवाः बलदर्पिताः त्वां नयिष्यन्ति वामोरु तरसा शुम्भसन्निधौ स्वलज्जां रक्ष तन्वङ्गी सागसं सर्वथा त्यज मानिता गच्छ तत्पार्श्वे मानपात्रं यतो असि वै क्व युद्धं निशितैः बाणैः क्व सुखं रतिसङ्गजं सार असारं परिच्छेद्य कुरु मे वचनं पठु भज शुम्भं निशुम्भं वा लब्धा असि परमं सुखं देवी उवाच सत्यं दूत महाभाग प्रवक्तुं निपुणो हि असि निशुम्भ शुम्भौ जानामि बलवन्तौ इति ध्रुवं प्रतिज्ञा मे कृता बाल्यात् अन्यथा सा कथं भवेत् तस्मात् ब्रूहि निशुम्भं च शुम्भं वा बलवत्तरं विना युद्धं न मे भर्ता भविता कोऽपि सौष्ठवात् जित्वा मां तरसा कामं करं गृह्णातु साम्प्रतं यदि युद्धे इच्छया समायातां विद्धि माम् अबलां नृप युद्धं देहि समर्थो असि वीरधर्मं समाचर विवेशी मम शूलात् चेत् पातालं गच्छमाचिरं त्रिदिवं च धरां त्यक्त्वा जीवित इच्छा यदस्तिते इति दूत वद आशु त्वं गत्वा पतिम् आदरात् स विचार्य यथा युक्तं करिष्यति महाबलः संसारे दूतधर्मो अयं यत्सत्यं भाषणं किल शत्रौ पत्यौ च धर्मज्ञ तथा त्वं कुरु माचिरं व्यास उवाच अथ तद्वचनं श्रुत्वा नीतिमद्बलसंयुतं हेतुयुक्तं प्रगल्भं च विस्मितः प्रययौ तदा गत्वा दैत्यपतिं दूतः विचार्य च पुनः पुनः प्रणम्य पादयोः प्रक्वः प्रत्युवाच नृपं च तं राजनीतिकरं वाक्यं मृदु पूर्वं प्रियं वचः दूत उवाच सत्यं प्रियं च वक्तव्यं तेन चिन्तापरो हि अहं सत्यं प्रियं च राजेन्द्र वचनं दुर्लभं किल अप्रियं वदतां कामं राजा कुप्यति सर्वदा साक्षात् कुतः समायाता कस्य वा किं बलाबला न ज्ञानगोचरं किञ्चित् किं ब्रवीमि विचेष्टितं युद्धकामा मया दृष्टा गर्विता कटुभाषिणी तया यत् कथितं सम्यक् तत् शृणुष्व महामते मया बाल्यात् प्रतिज्ञा इयं कृता पूर्वं विनोदतः सखीनां पुरतः कामं विवाहं प्रति सर्वथा यो मां युद्धे जयेत् अद्दा दर्पं च विधुनोति वै तं वरिष्यामि अहं कामं पतिं समबलं किल न मे प्रतिज्ञा मिथ्या सा कर्तव्या नृपसत्तम तस्माद् युध्यस्व धर्मज्ञ जित्वा मां स्ववशं कुरु तया इति व्याहृतं वाक्यं श्रुत्वा अहं सम् उपागतः यदा इच्छसि महाराज तथा कुरु तव प्रियं सा युद्धार्थं कृतमतिः सा आयुधा सिंहगामिनी निश्चला वर्तते भूप यद्योग्यं तद् विधीयतां व्यास उवाच इति आकर्ण्य वचस्तस्य सुग्रीवस्य नराधिपः पप्रच्छ भ्रातरं शूरं समीपस्थं महाबलं शुम्भ उवाच भ्रातः किम् अत्र कर्तव्यं ब्रूहि सत्यं महामते नारी एका योद्धुकामा अस्ति सम् आह्वयति साम्प्रतम् अहं गच्छामि सङ्ग्रामे त्वं वा गच्छ बलान्वितः यद् रोचते निशुम्भ अत्र तत्कर्तव्यं मया किल निशुम्भ उवाच न मया न त्वया वीर गन्तव्यं रणमूर्धनि प्रेषयस्व महाराज त्वरितं धूम्रलोचनं स गत्वा तां रणे जित्वा गृहीत्वा चारुलोचना आगमिष्यति शुम्भ अत्र विवाहः संविधीयतां व्यास उवाच तन्निशम्य वचस्तस्य शुम्भः भ्रातुः कनीयसः कोपात् सम्प्रेषयामास पार्श्वस्थं धूम्रलोचनं शुम्भ उवाच धूम्रलोचन गच्छ आशु सैन्येन महतावृतः गृहीत्वा आनय तां मुग्धां स्ववीर्य मदमोहितां देवः वा दानवः वापि मनुष्यः वा महाबलः तत् पार्ष्टिग्राहतां प्राप्तः हन्तव्यः तरसा
त्वया तत्पार्श्ववर्तिनीं काळीं हत्वा सङ्गृह्य तां पुनः शीघ्रम् अत्र आगच्छ कृत्वा कार्यम् अनुत्तमं रक्षणीया त्वया साधि मुञ्चन्ति मृदुमार्गणान् यत्नेन महता वीर मृदुदेहा कृशोदरी तत्सहायाश्च हन्तव्याः ये रणे शस्त्रपाणयः सर्वतासान् हन्तव्या रक्षणीया प्रयत्नतः व्यास उवाच इति आदिष्टः तदा राज्ञा तरसा धूम्रलोचनः प्रणम्य शुम्भं सैन्येन वृतः शीघ्रं ययौ रणे असाधूनां सहस्राणां षष्ट्या तेषां वृतस्तदा स ददर्श ततो देवीं रम्य उपवनसंस्थितां दृष्ट्वा तां मृगशावाक्षीं विनयेन समन्वितः उवाच वचनं श्लक्ष्णं हेतुमद् रसभूषितं शृणु देवी महाभागे शुम्भः त्वद्विरहातुरः दूतं प्रेषितवान् पार्श्वे तव नीतिविशारदः रसभङ्ग भय उद्विग्नः सामपूर्वं त्वयि स्वयं तेन आगत्य वचः प्रोक्तं विपरीतं वरानने वचसा तेन मे भर्ता चिन्ताविष्टमना नृपः बभूव रसमार्गज्ञे शुम्भः कामविमोहितः दूतेन तेन न ज्ञातं हेतु गर्भं वचस्तव यो मां जयति सङ्ग्रामे यदुक्तं कठिनं वचः न ज्ञातः तेन सङ्ग्रामः द्विविधः खलु मानिनी रतिजः अत उत्साहजगश्च पात्रभेदे विविच्चितः रतिजः त्वयि वामोरु शत्रोः उत्साहजः स्मृतः सुखदः प्रथमः कान्ते दुःखश्च अरिजः स्मृतः जानामि अहं वरारोहे भवत्याः मानसं किल रतिसङ्ग्राम भावः ते हृदये परिवर्तते इति तज्ञं विदित्वा मां त्वत्सकाशं नराधिपः प्रेषयामास शुम्भः अद्य बलेन महतावृतं चतुरा असि महाभागे शृणु मे वचनं मृदु भज शम्भुं त्रिलोकेशं देवदर्पनिबर्हणं पट्टराज्ञी प्रिया भूत्वा भुङ्क्ष्व भोगान् अनुत्तमान् जेष्यति त्वा महाबाहुः शुम्भः कामबलार्थवित् विचित्रान् कुरु हावांस्त्वं सोऽपि भावान् करिष्यति भविष्यति कालिका इयं तत्र वै नर्मसाक्षिणी एवं सङ्गरयोगेन पतिः मे परमार्थवित् जित्वा त्वां शुकशय्यायां परिश्रान्तं करिष्यति रक्तदेहां नकाघातैः दन्तैश्च खण्डित अधरां स्वेदक्लिन्नां भग्नां त्वां संविधास्यति भूपतिः भविता मानसः कामः रतिसङ्ग्रामजः तव दर्शनात् वश एवास्ते शुम्भः सर्वात्मना प्रिये वचनं कुरु मे पत्यं हितकृत् चापि पेशलं भज शुम्भं गणाध्यक्षं मानिनी या अतिमानिनी मन्दभाग्याश्च ते नूनं हि अस्त्रयुद्धप्रियाश्च ये न तदर्हा असि कान्ते त्वं सदा सुरतवल्लभे अशोकं कुरु राजानं पादाघातविकासितम् बकुलं सीदुसेकेन तथा कुरबकं कुरु इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां पञ्चमस्कन्धे देवी महात्म्ये देवी पार्श्वे धूम्रलोचन दूतप्रेषणं नाम चतुर्विंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ पञ्चविंशोऽध्यायः। व्यास उवाच इत्युक्त्वा विरराम असौ वचनं धूम्रलोचनः प्रत्युवाच तदा काली प्रगस्य ललितं वचः विदूषको असि जाल्म त्वं शैलेषु इव भाषसे वृथा मनोरथान् चित्ते करोषि मधुरं वदन् बलवान् बलसंयुक्तः प्रेषितो असि दुरात्मना कुरु युद्धं वृथावादं मुञ्च मूढमते अधुना हत्वा शुम्भं निशुम्भं च
त्वदन्यान् वा बल अधिकान् देवी क्रुद्धा शराघातैः व्रजिष्यति निजालयं क्व असौ मन्दमतिः शुम्भः क्व वा विमोहिनी अयुक्तः खलु संसारे विवाह विधिः एतयोः सिंही किं तु अतिकामार्था जम्बुकं कुरुते पतिं करिणी गर्दभं वापि गवयं सुरभिः किमु गच्छ शुम्भं निशुम्भं च वद सत्यं वचो मम कुरु युद्धं न चेत् याहि पातालं तरसा अधुना व्यास उवाच कालिकायाः वच श्रुत्वा स दैत्यः धूम्रलोचनः ताम् उवाच महाभाग क्रोधसंरक्तलोचनः ददृशे त्वां निगत्य आजौ सिंहं च मदगर्वितं गृहीत्वा येनां गमिष्यामि राजानं प्रति अहं किल रसभङ्गभयात् काळी बिभेमि तु इह साम्प्रतं नो चेत् त्वां निशितैः बाणैः हन्मि अद्य कलहप्रिये कालिका उवाच किं विकत्तसि मन्दात्मन् न अयं धर्मः धनुष्मतां स्वशक्त्या मुञ्च विशिकान् गन्तासि यमसंसदि व्यास उवाच तच्छ्रुत्वा वचनं दैत्यः संगृह्य कार्मुकं दृढं कालिकां तां शरासारैः ववर्ष अतिशिलाशितैः देवाः तु प्रेक्षकाः तत्र विमानवरसंस्थिताः तां स्तुवन्तः जयेति ऊचुः देवीं शक्रपुरोगमाः तयोः परस्परं युद्धं प्रवृत्तं च अतिदारुणं बाणखड्गगदाशक्ति मुसलादिभिः उत्कटम् कालिका बाणपातैस्तु हत्वा पूर्वं करान् अथ बभञ्ज तद्रथं व्यूढं जहास च मुहुर्मुहुः स च अन्यं रथम् आरूढः कोपेन प्रज्वलन्निव बाणवृष्टिं चकार उग्रां कालिका उपरि भारत सा अपि चिच्छेद तरसा तस्य बाणान् असङ्गतान् मुमोच अन्यान् उग्रवेगान् दानव उपरि कालिका तैः बाणैः निगताः तस्य पार्ष्णिग्राहाः सहस्रशः बभञ्ज च रथं वेगात् सूतं हत्वा करानपि चिच्छेद तद्धनुः सद्यः बाणैः उरगसन्निभैः मुदं चक्रे सुराणां सा शङ्खनादं तथा अकरोत् वीरतः परिगं गृह्य सर्वलोहमयं दृढम् आजगाम रथोपस्थं कुपितः धूम्रलोचनः वाचा निर्भत्सयन् कालीं कराळः कालसन्निभः अद्य एव त्वां हनिष्यामि कुरूपे पिङ्गलोचने इत्युक्त्वा सहसा आगत्य परिगं क्षिपते यदा हुङ्कारेण एव तं भस्म चकार तरसा अम्बिका दृष्ट्वा भस्मीकृतं दैत्यं सैनिकाः भयविह्वलाः चक्रुः पलायनं सद्यः हा तात इति अब्रुवन् पति देवाः तं निगतं दृष्ट्वा दानवं धूम्रलोचनं मुमुचुः पुष्पवृष्टिं ते मुदिताः गगने स्थिताः रणभूमिः तदा राजन् दारुणा समपद्यत निहतैः दानवैः अश्वैः करैश्च वारुणैः तथा गृध्राः काकावटाः शेनाः वरफाः जम्बुकाः तथा ननृतुश्चक्रुषुः प्रेतान् पतितान् रणभूमिषु अम्बिका तद् रणस्थानं त्यक्त्वा दूरं स्थलान्तरे गत्वा चकार चापि उग्रं शङ्खनादं भयप्रदं तं श्रुत्वा दरशब्दं तु शुम्भः सद्मनि संस्थितः दृष्ट्वा अथ दानवान् भग्नान् आगतान् रुधिर उच्चितान् छिन्नपाद कर अक्षांश्च मञ्चक आरोपितानपि भग्नपृष्ठकटिग्रीवान् क्रन्दमानान् अनेकशः वीक्ष्य शुम्भः निशुम्भश्च क्व गतः धूम्रलोचनः कथं भग्नाः समायाताः न आनीताः आनीता किं वरानना सैन्यं कुत्र गतं मन्दाः कथयन्तु यदा उचितं कस्य अयं शङ्खनादः अद्य श्रूयते भयवर्धनः गणा ऊचुः बलं च पातितं सर्वं निगतो धूम्रलोचनः कृतं कालिकया कर्म रणभूमौ अमानुषं शङ्खनादः अम्बिकायाः तु गगनं व्याप्य राजते हर्षदः सुरसङ्गानां दानवानां च शोककृत् यदा निपातिताः सर्वे तेन केसरिणा विभो रथा भग्ना हयाश्चैव बाणपातैः विनाशिताः गगनस्थाः सुराः चक्रुः पुष्पवृष्टिं मुदान्विताः दृष्ट्वा भग्नं बलं सर्वं
सर्वं पातितं धूम्रलोचनं निश्चयः तु कृतो अस्माभिः जयो नैव भवेतिति विचारं कुरु राजेन्द्र मन्त्रिभिः मन्त्रवित्तमैः विस्मयो अयं महाराज यदि एका जगदम्बिका भवद्भिः सह युद्धाय संस्थिता सैन्यवर्जिता निर्भया एकाकिनी बाला सिंहारूढा मदोत्कटा चित्रम् एतत् महाराज भासते अद्भुतम् अञ्जसा सन्धिर्वा विग्रहो वा अद्य स्थानं निर्याणमेव च मन्त्रयित्वा महाराज कुरु कार्यं यदा रुचि तत्सन्निधौ बलं नास्ति न तथापि शत्रुतापन पाष्णिग्राहाः सुराः सर्वे भविष्यन्ति किल आपदि समये तत्समीपस्थौ ज्ञातौ च हरिशङ्करौ लोकपालाः समीपे अद्य वर्तन्ते गगने स्थिताः रक्षो गणाश्च गन्धर्वाः किन्नराः मानुषाः तथा तत्सहायाश्च मन्तव्याः समये सुरतापन अस्माकं मतिमानेन ज्ञायते सर्वथा ईदृशम् अम्बिकायाः सहाय आशा तत्कार्य आशा न काचन एका नाशयितुं शक्ता जगत्सर्वं चराचरं काकतादानवानां तु सर्वेषाम् इति निश्चयः इति ज्ञात्वा महाभाग यथा रुचि तथा कुरु हितं सत्यं मितं वाक्यं वक्तव्यम् अनुयायिभिः व्यासोवाच तच्छ्रुत्वा वचनं तेषां शुम्भः परबल अर्दनः कनीयांसं समानीय पप्रच्छ रहसि स्थितः भ्रातः कालिकया अद्य एव निगतः धूम्रलोचनः बलं च शातितं सर्वं गणाः भग्नाः समागताः अम्बिका शङ्खनादं वै करोति मदगर्विता ज्ञानिनां चैव दुर्गेया गतिः कालस्य सर्वथा तृणं वज्रायते नूनं वज्रं चैव तृणायते बलवान् बलहीनः स्यात् देवस्य गतिः ईदृशी पृच्छामि त्वां महाभाग किं कर्तव्यम् इतः परम् अभोग्या च अम्बिका नूनं कारणात् अत्र च आगता युक्तं पलायनं वीर युद्धं वा वद सत्वरं लघुं ज्येष्ठं विजानामि त्वामहं कार्यसङ्कटे निशुम्भ उवाच न वा पलायनं युक्तं न दुर्गग्रहणं तथा युद्धमेव परं श्रेयः सर्वथा एव अनया अनग स सैन्यो अहं गमिष्यामि रणे तु प्रवराश्रितः हत्वा ताम् आगमिष्यामि तरसा तु अबलाम् इमाम् अथवा बलवद्दैवात् अन्यथा चेत् भविष्यति मृते मयि त्वया कार्यं विमृश्य च पुनः इति तस्य वचः श्रुत्वा शुम्भः प्रोवाच च अनुजं तिष्ठ त्वं चण्डमुण्डौ द्वौ गच्छेतां बलसंयुतौ शशकग्रहणाय अत्र न युक्तं गजमोचनं चण्डमुण्डौ महावीरौ तां हन्तुं सर्वथा क्षमौ इत्युक्त्वा भ्रातरं शुम्भः सम्भाष्य च महाबलौ उवाच वचनं राजा चण्डमुण्डौ पुरस्थितौ गच्छतं चण्डमुण्डौ द्वौ स्वसैन्यपरिवारितौ हन्तुं ताम् अबलां शीघ्रं निर्लज्जां मदगर्वितां गृहीत्वा अथ निहत्य आजौ कालिकां पिङ्गलोचनाम् आगम्यता महाभागौ कृत्वा कार्यं महत्तरं सा न आयाति गृहीतापि गर्विता च अम्बिका यदि तदा बाणैः महातीक्ष्णैः हन्तव्या आहवमण्डिता इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां पञ्चमस्कन्धे देव्या सह युद्धाय चण्डमुण्डप्रेषणं नाम पञ्चविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ षड्विंशोऽध्यायः। व्यास उवाच इति आज्ञप्तौ तदा वीरौ चण्डमुण्डौ महाबलौ जग्मतुः तरसा एव आजौ सैन्येन महता अन्वितौ दृष्ट्वा तत्र स्थितां देवीं देवानां हितकारिणीं ऊचतुः तौ महावीर्यौ तदा साम अन्वितं वचः बाले त्वं किं न जानासि शुम्भं सुरबलार्दनं निशुम्भं च महावीर्यं तुराषाढ विजय उद्धतं त्वम् एका असि वरारोहे कालिका सिंहसंयुता जेतुमिच्छसि दुर्बुद्धे शुम्भं सर्वबलान्वितं मतिदः कोऽपि ते नास्ति वा नारी वापि नरः अपि वा देवाः त्वां प्रेरयन्ति एव विनाशाय तव एव ते विमृश्य कुरु तन्वङ्गी कार्यं स्वपरयोः बलम् 18 भुजत्वात् त्वं गर्वं च कुरुषे मृषा किं भुजैः बहुभिः व्यर्थैः आयुधैः किं श्रमप्रदैः शुम्भस्य अग्रे सुराणां वै जेतुः समरशालिनः ऐरावत करच्छेदुः दन्ति धारणकारिणः
जैनः सुरसङ्गानां कार्यं कुरु मनोगतं वृथा गर्वयसे कान्ते कुरु मे वचनं प्रियं हितं तव विशालाक्षि सुखदं दुःखनाशनं दुःखदानि च कार्याणि त्याज्यानि दूरतः बुधैः सुखदानि च सेव्यानि शास्त्रतत्त्वविशारदैः चतुरा असि पिक आलापे पश्य शुम्भबलं महत् प्रत्यक्षं सुरसङ्गानां मर्दनेन महा उदयं प्रत्यक्षं च परित्यज्य वृथा एव अनुमितिः किल सन्देहसहिते कार्ये न विपश्चित् प्रवर्तते शत्रुः सुराणां परमः शुम्भः समरदुर्जयः तस्मात् त्वां प्रेरयति अत्र देवाः दैत्येश पीडिताः तस्मात् तद्वचनैः स्निग्धैः वञ्चिता असि शुचिस्मिते दुःखाय तव देवानां शिक्षा स्वार्थस्य साधिका कार्यमित्रं परिक्षिप्य धर्ममित्रं सम् आश्रयेत् देवाः स्वार्थपराः कामं त्वाम् अहं सत्यम् अब्रवं भज शुम्भं सुरेशानं जेतारं भुवनेश्वरं चतुरं सुन्दरं शूरं कामशास्त्रविशारदम् ऐश्वर्यं सर्वलोकानां प्राप्स्यसे शुम्भशासनात् निश्चयं परमं कृत्वा भर्तारं भज शोभनं व्यास उवाच इति तस्य वच श्रुत्वा चण्डस्य जगदम्बिका मेघगम्भीरनिनदं जगर्ज पुनरब्रवीत् गच्छ जाल्म मृषा किं त्वं भाषसे वञ्चकं वचः त्यक्त्वा हरिहरादींश्च शुम्भं कस्मात् भजे पतिं न मे कश्चित् पतिः कार्यः न कार्यं पतिना सह स्वामिनी सर्वभूतानाम् अहमेव निशामय शुम्भा मे बहवः दृष्टा निशुम्भाश्च सहस्रशः घातिताश्च मया पूर्वं शतशः दैत्यदानवाः मम अग्रे देववृन्दानि विनष्टानि युगे युगे नाशं यास्यन्ति दैत्यानां यूतानि पुनरद्य वै काल एव आगतः अस्ति अत्र दैत्यसंहारकारकः वृथा त्वं कुरुषे यत्नं रक्षणाय आत्मसन्ततेः कुरु युद्धं वीर धर्मरक्षायै त्वं महामते मरणं भावि दुस्त्याज्यं यशः रक्ष्यं महात्मभिः किं ते कार्यं निशुम्भेन शुम्भेन च दुरात्मना वीरधर्मं परं प्राप्य गच्छ स्वर्गं सुरालय शुम्भो निशुम्भश्चैव अन्ये ये च अत्र तव बान्धवाः सर्वे तव अनुगाः पश्चात् आगमिष्यन्ति साम्प्रतं क्रमशः सर्वदैत्यानां करिष्यामि अद्य संक्षयं विषादं त्यज मन्दात्मन् कुरु युद्धं विशाम्पते त्वाम् अहं निहनिष्यामि भ्रातरं तव साम्प्रतं ततः शुम्भं निशुम्भं च रक्तबीजमदोत्कटम् अन्यांश्च दानवान् सर्वान् हत्वा अहं स्मर अङ्गणे गमिष्यामि यथा स्थानं तिष्ठ वा गच्छ वा द्रुतं गृहाण अस्त्रं वृता पुष्ट कुरु युद्धं मया अधुना किं जल्पसि मृषा वाक्यं सर्वथा कातरप्रियं व्यासोवाच तया इत्थं प्रेरितौ दैत्यौ चण्डमुण्डौ क्रुधा अन्वितौ जयाशब्दं तरसाघोरं चक्रतुः बलदर्पितौ सापि शङ्खस्वनं चक्रे पूरयन्ती दिशो दश सिंहो अपि कुपितः तावत् नादं समकरोद्बली तेन नादेन शक्राद्याः जगृषुः अमराः तदा मुनयः यक्षगन्धर्वाः सिद्धाः साध्याश्च किन्नराः युद्धं परस्परं तत्र जातं कातरभीतिदं चण्डयोः तीव्रं बाणखड्गगदादिभिः चण्डमुक्तान् शरान् देवी चिच्चेद निशितैः शरैः मुमोच पुनरुग्रान् सा बाणांश्च पन्नगानिव गगनं चादितं तत्र सङ्ग्रामे विशिकैः तदा शलवैः इव मेघान्ते कर्षकाणां भयप्रदैः मुण्डो अपि सैनिकैः सार्धं पपात तरसारणे मुमोच बाणवृष्टिं वै क्रुद्धः परमदारुणः बाणजालं महद्दृष्ट्वा क्रुद्धा तत्र अम्बिकाभृशं कोपेन वदनं तस्याः बभूव घनसन्निभं कदलीपुष्पनेत्रं च भ्रुकुटिकुटिलं तदा निष्क्रान्ता च तदा काली ललाटा फलकादृतं व्याघ्रचर्म अम्बरा क्रूरा गजचर्म उत्तरीयका मुण्डमाला धराघोरा शुष्कवापी सम उदरा खड्गपाशधरा अतीव भीषण भयदायिनी खट्वाङ्गधारिणी रौद्रा कालरात्रिः इव अपरा विस्तीर्णवदना जिह्वां चालयन्ती मुहुर्मुहुः विस्तार जगना वेगात् जगान असुरसैनिकान् करे कृत्वा महावीरान् तरसासारुषान्विता मुखे चिक्षेप दैतेयान् पिपेश दशनैः शनैः गजान् घण्टा अन्वितान् हस्ते गृहीत्वा निददौ मुखे स आरोहान्
भक्षयित्वा आजौ सा अट्टहासं चकारः तथैव तुरगान् उष्ट्रान् तथा सारथिभिः सह निक्षिप्य वक्त्रे दशनैः चर्वयति अतिभैरवं हन्यमानं बलं प्रेक्ष्य चण्डमुण्डौ महासुरौ चादयामास तु गोदेवीं बाण आसारैः अनन्तरैः चण्डकरश्चायं चक्रं चक्रधरायुधं चिक्षेपतरसा देवीं ननाद च मुहुर्मुहुः नदन्तं वीक्ष्य तं काली रथाङ्गं च रविप्रभं बाणेन एकेन चिच्छेद सुप्रभं तत् सुदर्शनं तं जगान शरैः तीक्ष्णैः चण्डं चण्डी शिलाशितैः मूर्छितः असौ पपात उर्व्यां देवी बाण अर्दितः वृषम् पतितं भ्रातरं वीक्ष्य मुण्डः दुःखार्दितः तदा चकार शरवृष्टिं च चकालिका उपरि कोपतः चण्डिका मुण्डनिर्मुक्तां शरवृष्टिं सुदारुणाम् ईशिका अस्त्रैः बलात् मुक्तैः चकार तिलशकक्षणात् अर्धचन्द्रेण बाणेन ताडयामास तं पुनः पतितः असौ महावीर्यः मेदिन्यां मदवर्जितः हाहाकारः महानासीत् दानवानां बले तदा जगृषुः अमराः सर्वे गगनस्थाः गतव्यताः विहाय मूर्छां चण्डः तु सङ्गृह्य महतीं गदां तरसा ताडयामास कालिकां दक्षिणे भुजे वञ्चयित्वा गदाघातं तं भवन्द महासुरं तरसा बाणपाशेन मन्त्रमुक्तेन कालिका उत्थिताः तु तदा मुण्डः बद्धं दृष्ट्वा अनुजम्बलात् आजगाम सुसन्नद्धः शक्तिं कृत्वा करे दृढाम् आगच्छन्तं तदा काली दानवं वीक्ष्य सत्वरं बबन्ध तरसा तं तु द्वितीयं भरातरं वृषं गृहीत्वा तौ महावीर्यौ चण्डमुण्डौ शशौ इव कुर्वती विपुलं हासम् आजगाम अम्बिकां प्रति आगत्य ताम् अथ उवाच गृहाण इमौ पशुप्रिये रणयज्ञार्थम् आनीतौ दानवौ रणदुर्जयौ तौ आनीतौ तदा वीक्ष्य चण्डिका तौ वृकौ इव अम्बिका कालिकां प्राह माधुरी संयुतं वचः वदं मा कुरु मा मुञ्च चतुरा असि रणप्रिये देवानां कार्यसिद्धिः कर्तव्या तरसा त्वया व्यास उवाच इति तस्य वचः श्रुत्वा कालिका प्राहतां पुनः युद्धयज्ञे अतिविख्याते खड्गयूपे प्रतिष्ठिते आलम्बं च करिष्यामि यथा हिंसा न जायते इत्युक्त्वा सा तदा देवी खड्गेन शिरसि तयोः चकर्त तरसा काली पपौ च रुद्रं मुदा एवं दैत्यो हतौ दृष्ट्वा मुदिता उवाच च अम्बिका कृतं कार्यं सुराणां ते ददामि अद्य वरं शुभं चण्डमुण्डौ हतौ यस्मात् तस्मात् ते नाम कालिके चामुण्डा इति सुविख्यातं भविष्यति धरातले इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रनाम संहितायां पंचमस्कन्धे चण्डमुण्डवधेन देव्याः चामुण्डा इति नामवर्णनं नाम षड्विंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ सप्तविंशोऽध्यायः। व्यास उवाच हतौ तौ द्वानवौ दृष्ट्वा हतशेषाः च सैनिकाः पलायनं ततः कृत्वा जग्मुः सर्वे नृपं प्रति भिन्न अङ्गाः विशिकैः केचित् छिन्नकराः तथा रुधिरस्रावदेहाश्च रुदन्तः अव्ययुः पुरे गत्वा दैत्यपतिं सर्वे चक्रुः बुम्बारवं मुहुः रक्ष रक्ष महाराज भक्ष्यति अद्य कालिका तया हतौ महावीरौ चण्डमुण्डौ सुर अर्धनौ भक्षिताः सैनिकाः सर्वे वयं भग्नाः भयातुराः भीतिं च रणस्थानं कृतं कालिकया प्रभो पातितैः गज वीर अश्वैः दासरेक पथादिभिः शोणित वोगवहाः कुल्याः कृताः मांस अतिकर्दमा केशशैवलिनी भग्न रथ चक्र विराजिता छिन्न बाह्वादि मत्स्याड्या शीर्षतुम्बीफल अन्विता भयदा कातराणां वै सुराणां मोदवर्धिनी कुलं रक्ष महाराज पातालं गच्छ सत्वरं क्रुद्धा देवी क्षयं सद्य करिष्यति न संशयः सिंहो अपि भक्ष्यति आजौ दानवान् धनुजेश्वर तथा एव कालिका देवी हन्ति बाणैः अनेकदा
तस्मात् त्वमपि राजेन्द्र मरणाय मृषामतिं करोषि सहितः भ्रात्रा शुम्भेन कुपित आशयः किं करिष्यति न आर्या एषा क्रूरा कुलविनाशिनी यस्याः हतः महाराज यस्याः हेतोः महाराज हन्तुमिच्छसि बान्धवान् दैवादीनौ महाराज लोके जयपराजयौ अल्पार्थाय महद्दुःखं बुद्धिमान् न प्रकल्पयेत् चित्रं पश्य विदेहे कर्म यद् अधीनं जगत्प्रभो निगता राक्षसाः सर्वे स्त्रिया पश्य एकया अनया जेता त्वं लोकपालानां सैन्ययुक्तः हि साम्प्रतम् एका प्रार्थयते बाला युद्धाय इति सुसम्भ्रमः पुरा त्वया तपस्तप्तं पुष्करे देवता अयने वरदानाय सम्प्राप्तः ब्रह्मा लोकपितामहः दात्रा उक्तः त्वं महाराज वरं वरय सुव्रत तदा त्वया अमरत्वं च प्रार्थितं ब्रह्मणः किल देवैः दैत्यमनुष्येभ्यः न भवेत् मरणं मम सर्प किन्नर यक्षेभ्यः पुल्लिङ्गवाचकादिभिः वाचकात् अपि तस्मात् त्वां हन्तु कामा एषा प्राप्ता योषिद्वरा प्रभो युद्धं मा कुरु राजेन्द्र विचार्य एवं दिया अधुना देवी हि एषा महामाया प्रकृतिः परमामथा कल्पान्तकाले राजेन्द्र सर्वसंहारकारिणी उत्पादयित्री लोकानां देवानाम् ईश्वरी शुभा त्रिगुणा तामसी देवी सर्वशक्तिसमन्विता अजय्या च अक्षय्या नित्या सर्वज्ञा च सदा उदिता वेदमाता च गायत्री संध्या सर्वसुर आलया निर्गुणा सगुणा सिद्धा सर्वसिद्धिप्रदा अव्यया आनन्ददा गौरी देवानाम् अभयप्रदा एवं ज्ञात्वा महाराज वैरभावं त्यज अनया शरणं व्रज राजेन्द्र देवी त्वं पालयिष्यति आज्ञाकरः भव एतस्याः सञ्जीवय निजं कुलं हतशेषाश्च ये दैत्याः ते भवन्तु चिर आयुषः व्यास उवाच इति तेषां वचः श्रुत्वा शुम्भः सुरबलार्दनः उवाच वचनं तथ्यं वीरवर्य गुणान्वितं शुम्भ उवाच मौनं कुर्वन्तु भो मन्दाः यूयं भग्नाः रणाजिरात् शीघ्रं गच्छत पातालं जीवित आशा बलीयसि दैवादीनं जगत्सर्वं का चिन्ता अत्र जये मम देवाः तथैव ब्रह्माद्याः दैवादीनाः वयं यथा ब्रह्मा विष्णुश्च रुद्रो अयं यमः अग्निः वरुणः तथा सूर्यचन्द्र तथा शक्रः सर्वे देववशाः किल का चिन्ता तर्हि मे मन्दाः यद्भावि तद्भविष्यति उद्यमः तादृशः भूयात् यादृशी भवितव्यता सर्वथा एवं विचार्य एव न शोचन्ति बुधाः क्वचित् स्वधर्मं न त्यजन्ति इह ज्ञानिनः मरणाद्भयात् सुखं दुःखं तथैव आयुः जीवितं मरणं नृणां काले भवति सम्प्राप्ते सर्वथा दैवनिर्मितं ब्रह्मा पतति काले स्वे विष्णुश्च पार्वतीपतिः नाशं गच्छन्ति आयुषः अन्ते सर्वे देवाः स वासवाः तथा अहमपि कालस्य वशगः सर्वथा अधुना नाशं जयं वा गन्तास्मि स्वधर्मपरिपालनात् आहूतः अपि अनया कामं युद्धाय अबलया किल कथं पलायनपरः जीवेयं शरदां शतं करिष्यामि अद्य संग्रामं यद्भावि तद्भवतु इह जयो वा मरणं वापि स्वीकरोमि यथा तथा दैवं मिथ्या इति विद्वांसः वदन्ति उद्यमवादिनः युक्तियुक्तं वचः तेषां ये जानन्ति अभिभाषितम् उद्यमेन विना कामं न सिद्ध्यन्ति मनोरथाः कातरा एव जल्पन्ति यद्भाव्यं तद्भविष्यति अदृष्टं बलवत्मूढाः प्रवदन्ति न पण्डिताः प्रमाणं तस्य सत्त्वे किम् अदृश्यं दृश्यते कथम् अदृश्यं क्वापि दृष्टं स्यात् एषा मूर्खविभीषिका अवलम्बं विना एव एषा दुःखे चित्तस्य धारणा चक्री समीपे संविष्टा संस्थिता पिष्टकारिणी उद्यमेन विना पिष्टं न भवतु एव सर्वथा उद्यमे च कृते कार्यं सिद्धिं याति एव सर्वथा कदाचित् तस्य न्यूनत्वे कार्यं नैव भवेदपि देशं कालं च विज्ञाय स्वबलं शत्रुजं बलं कृतं कार्यं भवति एव
बृहस्पतिवचः यथा। व्यास उवाच इति निश्चित्य दैतेन्द्रः रक्तबीजं महासुरं प्रेषयामास संग्रामे सैन्येन महतावृतं। शुम्भ उवाच रक्तबीज महाबाहो गच्छ त्वं समराङ्गणे कुरु युद्धं महाभाग यथा ते बलम् आहितं। रक्तबीज उवाच महाराज न ते कार्या चिन्ता स्वल्पतरा अपि वा। अहं येनां हनिष्यामि करिष्यामि वशे तव। पश्य मे युद्धचातुर्यं क्व इयं बाला सुरप्रिया दासीं ते अहं करिष्यामि जित्वा इमां समरे बलात्। व्यास उवाच इति आभाष्य कुरुश्रेष्ठ रक्तबीजः महासुरः जगाम रथम् आरुह्य स्वसैन्यपरिवारितः। हस्ति अश्वरथपादाति वृन्दैश्च परिवेष्टितः निर्जगाम रथारूढः देवीं शैलोपरि स्थिताम्। तम् आगतं समालोक्य देवी शङ्खम् अवादयत्। भयदं सर्वदैत्यानां देवानां मोदवर्धनं श्रुत्वा शङ्खस्वनं च उग्रं रक्तबीजः अतिवेगवान् गत्वा समीपे चामुण्डां बभाषे वचनं मृदु। रक्तबीज उवाच बाले किं मां भीषयसि मत्वा त्वं कातरं किल। शङ्खनादेन तन्वङ्गी वेत्सि किं धूम्रलोचनं। रक्तबीजो अस्मि नाम्ना अहं त्वत्सकाशम् इह आगतः। यदि युद्ध इच्छा चेत् पिकालापे सज्जा भव भयं न मे। पश्य अद्य मे बलं कान्ते दृष्टा ये कातराः त्वया न अहं पङ्क्तिगतः तेषां कुरु युद्धं यथा इच्छसि। वृद्धाश्च सेविताः पूर्वं नीतिशास्त्रं श्रुतं त्वया पठितं च अर्थविज्ञानं विद्वद्गोष्ठी कृता अथवा साहित्य तन्त्रविज्ञानं चेद् अस्ति तव सुन्दरी। शृणु मे वचनं पथ्यं तथ्यं प्रमिति ब्रह्मितं रसानां च नवानां वै द्वौ एव मुख्यतां गतौ। शृङ्गारकः शान्तिरसः विद्वज्जनसभासु च तयोः शृङ्गार एव आदौ नृपभावे प्रतिष्ठितः। विष्णुः लक्ष्म्या सह आस्ते वै सावित्र्या चतुराननः। शच्या इन्द्रः शैलसुतया शङ्करः सखशेरते। वल्या वृक्षः मृगो मृग्या कपोत्या च कपोतकः। एवं सर्वे प्राणभृतः संयोगरसिकाः वृषम् अप्राप्तभोगविभवाः ये च अन्ये कातरा नराः भवन्ति यतयः ते वै मूढाः दैवेन वञ्चिताः असंसारसज्ञाः ते वञ्चिताः वञ्चन अपरैः मधुर आलापनिपुणैः रताः शान्तिरसैः ते क्व ज्ञानं क्व च वैराग्यं वर्तमाने मनोभवे। लोभे क्रोधे च दुर्दर्शे मोहे मतिविनाशके तस्मात् त्वमपि कल्याणी कुरु कान्तं मनोहरं। शुम्भं सुराणां जेतारं निशुम्भं वा महाबलं। व्यास उवाच इत्युक्त्वा रक्तबीजः असौ विरराम पुरस्थितः। श्रुत्वा जहास चामुण्डा कालिका च अम्बिका तथा। इति श्रीमद्भागवते महापुराणे अष्टादशसहस्रं संहितायां पंचमस्कन्धे रक्तबीजद्वारा देवी समीपे शुम्भनिशुम्भ संवादवर्णनं नाम 27ोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ 28ोऽध्यायः। व्यास उवाच कृत्वा हास्यं ततो देवी तम् उवाच विशाम्पते मेघगम्भीरया वाचा युक्तियुक्तमिदं वचः पूर्वमेव मया प्रोक्तं मन्दात्मन् किं विकर्तसे दूतस्य अग्रे यथा योग्यं वचनं हितः संयुतं सदृशे मम रूपेण बलेन विभवेन च त्रिलोक्यं यदि को अपि स्यात् तं पतिं प्रवृणोमि अहं। ब्रूहि शुम्भं निशुम्भं च प्रतिज्ञा मे पुरा कृता तस्मात् युध्यस्व जित्वा मां विवाहं विधिवत् कुरु। त्वं वै तद आज्ञया प्राप्तः तस्य कार्यार्थसिद्धये संग्रामं कुरु पातालं गच्छ वा पतिना सह। व्यास उवाच तच्छ्रुत्वा वचनं देव्याः स दैत्यः अमर्षपूरितः मुमोच तरसा बाणान् सिंहस्य उपरि दारुणान्। अम्बिका तान् शरान् वीक्ष्य गगने पन्नग उपमान् चिच्छेद सायकैः तीष्णैः लघुहस्ततया क्षणात्। अन्यैः जगानभिषिकैः रक्तबीजं महासुरम् अम्बिका चापनिर्मुक्तैः कर्णाकृष्टैः शिलाशितैः। देवी बाणहतः पापः मूर्छा
रथ उपरि पतिते रक्तबीजे तु हाहाकारकमहानभूत् सैनिकाः चुक्रुषुः सर्वे हतास्म इति च अब्रुवन् ततो बुम्बारवं श्रुत्वा शुम्भः परमदारुणम् उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः शुम्भ उवाच निर्यान्तु दानवाः सर्वे काम्बोजाः स्वबलैः वृताः अन्ये अपि अतिबलाः शूराः कालकेयाः विशेषतः व्यास उवाच इति आज्ञप्तं बलं सर्वं शुम्भेन च चतुर्विधं निर्जगाम मदाविष्टं देवी समरमण्डले तम् आगतं समालोक्य चण्डिका दानवं बलं निघण्टानादं चकार आशु भीषणं भयदं मुहुः यास्वनं शङ्खनादं च चकार जगदम्बिका तेन नादेन सा जाता काली विस्तारितानना श्रुत्वा तन्निनदं घोरं सिंहः देव्याश्चवाहनं जगर्ज सः अपि बलवान् जनयन् भयम् अद्भुतं तन्निनादम् उपश्रुत्य दानवाः क्रोधमूर्छिताः सर्वे चिक्षुपुः अस्त्राणि देवीं प्रति महाबलाः तस्मिन्नेव आयते युद्धे दारुणे लोमहर्षणे ब्रह्मादीनां च देवानां शक्तयः चण्डिकां येयुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तादृग्रूपाः तदा देव्यः प्राययुः समराङ्गणे ब्रह्माणि विरटारूढा स अक्षसूत्रकमण्डलुः आगता ब्रह्मणः शक्तिः ब्रह्माणि इति प्रतिश्रुता वैष्णवी गरुडारूढा शङ्खचक्रगदाधरा प्रपद्महस्ता सम आयाता पीताम्बरविभूषिता शाङ्करीतो वृषारूढा त्रिशूलवरधारिणी अर्धचन्द्रधरा देवी तथा अहिवलया शिवा कौमारी शिखि संरूढा शक्तिहस्तावरानना युद्धकामा सम आयाता कार्तिकेयस्वरूपिणी इंद्राणी सृष्टुवदना सुश्वेत गजवाहना वज्रहस्ता अतिरौद्रा रोषाढ्या संग्राम अभिमुखी ययौ वाराहि शूकर आकारा प्रौढप्रेतासना मथा नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः याम्या च महिषारूढा दण्डहस्ताभयप्रदा सम आयाता अथ संग्रामे यमरूपा शुचिस्मिता तथैव वारुणी शक्तिः कौबेरी च मदोत्कटा एवं विधाः तथा आकाराः ययुः स्वस्वलबलैः वृताः आगताः ताः समालोक्य देवी मुदमवाप च स्वस्था मुमुदिरे देवाः दैत्याश्च भयमाययुः ताभिः परिवृतः तत्र शङ्करः लोकशङ्करः समागम्य च संग्रामे चण्डिकाम् इति उवाचः हन्यताम् असुराः शीघ्रं देवानां कार्यसिद्धये निशुम्भं चैव शुम्भं च ये च अन्ये दानवाः स्थिताः हत्वा दैत्यबलं सर्वं कृत्वा च निर्भयं जगत् स्वानि च धिष्ण्यानि समागच्छन्तु शक्तयः देवा यज्ञभुजः सन्तु ब्राह्मणाः यजने रताः प्राणिनः सन्तु सन्तुष्टाः सर्वे स्थावरजङ्गमाः शमं यान्तु तथा उत्पाताः ईतयश्च तथा पुनः गणाः काले प्रवर्षन्तु कृषिः बहुफला तथा व्यास उवाच एवं ब्रुवति देवेशे शङ्करे लोकशङ्करे चण्डिकायाः शरीरात् निर्गता शक्तिः अद्भुता भीषणा अतिप्रचण्डा च शिवाशत निनादिनी घोररूपा अथ पंच आस्यम इत्युवाच स्मितानना देवदेव व्रज आशु त्वं दैत्यानाम् अधिपं प्रति दूतत्वं कुरु कामारे ब्रूहि शुम्भं स्मराकुलं निशुम्भं च मदोत्सिक्तं वचनात् मम शङ्कर मुक्त्वा त्रिविष्टपं यात यूयं पातालमाशु वै देवाः स्वर्गे सुखं यान्तु तुराशाट् स्व आसनं शुभम् प्राप्नोतु त्रिदिवं स्थानं यज्ञभागांश देवताः जीवित इच्छा च युष्माकं यदि स्यात्तु महत्तरा तर्हि गच्छत पातालं तरसा यत्र दानवाः अथवा बलमास्ताय युद्ध इच्छा मरणाय चेत् तदा आगच्छन्तु तृप्यन्तु मत्शिवाः पिशितेन वः व्यास उवाच तच्छ्रुत्वा वचनं तस्याः शूलपाणिः त्वरयान्वितः गत्वा आह दैत्यराजानं शुम्भं सदसि संस्थितं शिव उवाच राजन् दूतो अहम् अम्बायाः त्रिपुरान्तकरः हरः त्वत्सकाशम् इह आयातः हितं कर्तुं तव अखिलं त्यक्त्वा स्वर्गं तथा भूमिं यूयं गच्छत सत्वरम् पातालं यत्र प्रह्लादः बलिश्च बलिनाम्बरः अथवा मरणे इच्छा चेत् तर्हि आगच्छत सत्वरं सङ्ग्रामे वः हनिष्यामि सर्वान् एव अहम् आशु वै इत्युवाच महाराज्ञी युष्मत्कल्याणहेतवे व्यास उवाच इति दैत्यवरान् देवी वाक्यं पीयूषसन्निभं हितकृत् श्रावयित्वा स
प्रत्ययातश्च शूलभृत् यया असौ प्रेरितः शम्भुः दूतत्वे दानवान् प्रति शिवदूती इति विख्याता जाता त्रिभुवने अखिले ते अपि श्रुत्वा वचः देव्याः शङ्करोक्तं तु दुष्करं युद्धाय निर्ययुः शीघ्रं दंशिताः शस्त्रपाणयः तरसा रणम् आगत्य चण्डिकां प्रति दानवाः निर्जगृष्टो शरैः तीक्ष्णैः कर्णाकृष्टैः शिलाशितैः कालिकाशूलपातैः तान् गदा शक्ति विदारितान् कुर्वन्ति व्यचरत् तत्र भक्षयन्ति च दानवान् कमण्डलु जलाक्षेप गतप्राणान् महाबलान् ब्रह्माणि च अकरोत् तत्र दानवान् समराङ्गणे माहेश्वरी वृषारूढा त्रिशूलेन अतिरंहसा जगान दानवान् संख्ये पातयामास भूतले वैष्णवी चक्रपातेन गदापातेन दानवान् गतप्राणान् चकार आशु च उत्तमाङ्ग विवर्जितान् ऐन्द्री वज्रप्रहारेण पातयामास भूतले ऐरावतकर आघातपीडितान् दैत्यपुङ्गवान् वाराही तुण्डघातेन दंष्ट्राग्रपातनेन च जगानक्रोधसंयुक्ता शतशः दैत्यदानवान् नारसिंही नखैः तीव्रैः दारितान् दैत्यपुङ्गवान् भक्षयन्ति चचार आजौ ननाद च मुहुर्मुहुः शिवदूती अट्टहासैः पातयामास भूतले तां शकाद अथ चामुण्डा कालिका च त्वरान्विता शिखी संस्था च कौमारी कर्णाकृष्टैः शिलाशितैः निजगान रणे शत्रुन् देवानां च हिताय वै वारुणी पाशसम्बद्धान् दैत्यान् समरमस्तके पातयामास तत्पृष्ठे मूर्छितान् गतचेतनान् एवं मातृगणेन आजौ अतिवीर्य पराक्रमं मर्दितं दानवं सैन्यं पलायनपरं हि अभूत् बुम्बारवः तु सुमहान् अभूत् तत्र बलार्णवे पुष्पवृष्टिं तदा देवाः चक्रुः देव्याः गण उपरि तच्छ्रुत्वानेन दम्घोरं जयशब्दं च दानवाः रक्तबीजक चुकोपाशु दृष्ट्वा दैत्यान् पलायितान् गर्जमानान् सदा देवीन् वीक्ष्य दैत्यः महाबलः रक्तबीजस्तु तेजस्वी रणम् अभ्याययौ तदा स आयुधः रथसंविष्टः कुर्वन् जयशब्दम् अद्भुतम् आजगाम तदा देवीं क्रोधरक्तेक्षण उद्यतः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां पञ्चमस्कन्धे रक्तबीजेन दैत्याः युद्धवर्णनं नाम अष्टाविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ एकोनत्रिंशोऽध्यायः। व्यास उवाच वरदानम् इदं तस्य दानवस्य शिवार्पितम् अति अद्भुततरं राजन् शृणु तत् प्रब्रवीमि अहं। तस्य देहात् रक्तबिन्दुः यथा पतति भूतले समुत्पतन्ति दैतेयाः तद्रूपाः तत्पराक्रमाः असंख्याता महावीर्याः दानवाः रक्तसम्भवाः प्रभवन्ति अतिरुद्रेण दत्तः अस्ति अत्यद्भुतः वरः स तेन वरदानेन दर्पितः क्रोधसंयुतः अभ्यगात् तरसा संख्ये हन्तुं देवीं स कालिकां स दृष्ट्वा वैष्णवीं शक्तिं गरुडोपरि संस्थितां शक्त्या जगान दैत्येन्द्रः तां वै कमललोचनां गदया वारयामास शक्तिः सा शक्तिसंयुता अताडयच्च चक्रेण रक्तबीजं महासुरं रताङ्गहत देहात्तु बहुशुस्रावशोणितं व्रजाहतगिरेः शृङ्गान् निर्जरा इव गौरिकाः यत्र यत्र यदा भूम पतन्ति रक्तबिन्दवः समुत्तस्तुः तद् आकाराः पुरुषाश्च सहस्रशः ऐन्द्रितम् असुरं घोरं वज्रेण अभिजगान च रक्तबीजं कृदाविष्टा निस्ससार च शोणितं ततः तच्छतजात् जाताः रक्तबीजाः हि अनेकशः तद्वीर्याश्च तदाकाराः स आयुधाः युद्धदुर्मदाः ब्रह्माणि ब्रह्मदण्डेन कुपिता हि अहनत् वृषं माहेश्वरी त्रिशूलेन धारयामास दानवं नारसिंही नखाघातैः तं विव्याध महासुरम् अहनत् तुण्डघातेन क्रुद्धा तं राक्षस अधमं कौमारी च तदा शक्त्या वक्षसि येनम् अताडयत् सोऽपि क्रुद्धः शर आसारैः बिभेद निशितैः च ताः गदाशक्तिप्रहारैस्तु मातृः
सर्वाः पृथक् पृथक् शक्तयः तं शरा आघातैः बिभ्यदुः तत्प्रकोपिताः तस्य शस्त्राणि चिच्छेद चण्डिका स्वशरैः श्रितैः जगान अन्यैश्च विशिकैः तं देवी कुपिताभृशं तस्य देहाच्च सुस्राव रुधिरं बहुधा तु यत् तस्मात् तत्सदृशाः शूराः प्रादुरासन् सहस्रशः रक्तबीजैः जगद्व्याप्तं रुधिरवोग समुद्भवैः सन्नद्धैः स आयुधैः कामं कुर्वद्भिः युद्धम् अद्भुतं प्रहरन्तश्च तान् दृष्ट्वा रक्तबीजान् अनेकशः भयभीताः सुराः त्रेसुः विषण्णाः शोककर्षिताः कथम् अद्य क्षयं दैतेयाः गमिष्यन्ति सहस्रशः महाकायाः महावीर्याः दानवाः रक्तसम्भवाः एक च चण्डिका अत्र अस्ति तथा काली च मातरः एताभिः दानवाः सर्वे जेतव्याः कष्टमेव तत् निशुम्भः वा अथ शुम्भः वा सहसा बलसंवृतः आगमिष्यन्ति संग्रामे ततो अनर्थः महान् भवेत् व्यास उवाच एवं देवाः भय उद्विग्नाः चिन्ताम् आपुः महत्तरां यदा तदा अम्बिका प्राह कालीं कमललोचनां चामुण्डे कुरु विस्तीर्णं मदनं त्वरिताभृशं मच्छस्त्रपातसम्भूतं रुधिरं पिब सत्वरा भक्षयन्ति चररणे दानवान् अद्य कामतः हनिष्यामि शरैः तीक्ष्णैः गदा असि मुसलैः तदा कुरु विशालाक्षी पानं तद् रुधिरस्य च बिन्दुमात्रं यथा भूम्यां न पतेत अपि साम्प्रतं भक्ष्यमाणाः तदा दैतेयाः न च उत्पत्स्यन्ति च अपरे एवं येषां क्षयः नूनं भविष्यति च अन्यथा घातयिष्यामि अहं दैत्यं त्वं भक्षय च सत्वरा पिबन्ति क्षतजं सर्वं यतमान अरिक्षंक्षये इत्थं दैत्यक्षयं कृत्वा दत्त्वा राज्यं सुरालयम् इन्द्राय सुस्थिरं सर्वं गमिष्यामः यथा सुखं व्यासोवाच इति उक्ता अम्बिकया देवी चामुण्डा चण्डविक्रमा पपोच क्षतजं सर्वं रक्तबीजशरीरजम् अंबिका तं जगान आशु खड्गेन मुसलेन च चकाददेश शकल अंश चामुण्डा तान् कृशोदरी सोऽपि क्रुद्धः गदाघातैः चामुण्डां समघातयत् तथापि सा पपो आशु शतजं तम् अभक्षयत् ये अन्ये रुधिरजाः क्रूराः रक्तबीजाः महाबलाः ते अपि निष्पातिताः सर्वे भक्षिता गतशोणिताः कृत्रिमाः भक्षिताः सर्वे यस्तु स्वाभाविकः असुरः सोऽपि प्रपातितः हत्वा खड्गेन अतिविकण्डितः रक्तबीजे हते रौद्रे ये च अन्ये दानवाः रणे पलायनं ततः कृत्वा गतास्ते भयकम्पिताः हा हा इति विब्रुवन्तस्ते शुम्भं प्रोचुः स विह्वलाः रुधिर आरक्तदेहाश्च विगत अस्त्राः विचेतसः राजन् अंबिकया रक्तबीजः असौ विनिपातितः चामुण्डा तस्य देहातु पपो सर्वं च शोणितं ये च अन्ये दानवाः शूराः वाहनेन अतिरमसा सिंहेन निगताः सर्वे काल्या च भक्षिताः परे वयं त्वां कथितं राजन् आगता युद्धचेष्टितं चरितं च तदा देव्याः संग्रामे परम अद्भुतम् अजेया इयं महाराजा सर्वथा दैत्यदानवैः गन्धर्व असुर यक्षैश्च पन्नग उरग राक्षसैः अन्याः तत्र आगताः देव्यः इन्द्राणि प्रमुखाः भृशं युध्यमाना महाराजा वाहनैः आयुधैः युताः ताभिः सर्वं हतं सैन्यं दानवानां वर आयुधैः रक्तबीजो अपि राजेन्द्र तरसा विनिपातितः एकापि दुस्सहा देवी किं पुनः ताभिः अन्विता सिंहो अपि हन्ति संग्रामे राक्षसान् अमितप्रभः अतो विचार्य सचिवैः यद्युक्तं तद्विधीयतां न वैरम् अनया युक्तं सन्धिः एव सुखप्रदः आश्चर्यम् एतदखिलं यन्नारी हन्ति राक्षसान् रक्तबीजः अपि निगतः पीतं तस्यापि शोणितम् अन्ये निपतिताः दैत्याः संग्रामे अंबिकया नृप चामुण्डया च मांसं वै भक्षितं सकलं रणे वरं पातालगमनं तस्याः सेवा अथवा वरा न तु युद्धं महाराजा कार्यम् अंबिकया सह न नारी प्राकृता हि एषा देवकार्यार्थसाधिनी माया इयं प्रबला देवी शपयन्ति इयम् उत्थिता व्यास उवाच इति तेषां वचस्तथ्यं श्रुत्वा कालविमोहितः मुमुर्षुः प्रत्युवाच इदं शुम्भः प्रस्फुरित अधरः शुम्भ उवाच यूयं गच्छत पातालं शरणं वा भयातुराः हनिष्यामि अहमद्य एव ताश्च समुद्यतः
जित्वा सर्वान् सुरान् आजौ कृत्वा राज्यं सुपुष्कलं कथं नारीभय उद्विग्नः पातालं प्रविशामि अहं निगत्य पार्षदान् सर्वान् रक्तबीजमुखान् रणे प्राणत्राणाय गच्छामि हित्वा किं विपुलं यशः मरणं तु अनिवार्यं वै प्राणिनां कालकल्पितं यद्भयं जन्मना उपातं त्यजेत् कः दुर्लभं यशः निशुम्ब अहं गमिष्यामि रथारूढः रणाजिरे हत्वा ताम् आगमिष्यामि न आगमिष्यामि च अन्यथा त्वं तु सेनायुतः वीरपार्ष्णिग्राहकः भवस्य मे तरसा तां शरैः तीक्ष्णैः नारीं नय यमालये निशुम्ब उवाच अहमद्य हनिष्यामि गत्वा दुष्टां च कालिकाम् आगमिष्यामि अहं शीघ्रं गृहीत्वा ताम् अथ अम्बिकां मा चिन्तां कुरु राजेन्द्र वराकायाः तु कारणे क्व एषा बाला क्व मे बाहुवीर्यं विश्ववशं करं त्यक्त्वा आर्तिं विपुलां भ्रातः भुङ्क्ष्व भोगान् अनुत्तमान् आनयिष्यामि अहं कामं मानिनी मानसंयुतां मयि तिष्ठति ते राजन् न युक्तं गमनं रणे गत्वा अहम् आनयिष्यामि तवार्थे वै जयश्रियम् व्यास उवाच इत्युक्त्वा भ्रातरं ज्येष्ठं कनीयान् बलगर्वितः रथमास्थाय विपुलं सन्नद्धः स्वबलावृतः जगाम तरसा तूर्णं संगरे कृतमङ्गलः संस्तुतः बन्दिसूतैश्च स आयुधः स परिष्करः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां पञ्चमस्कन्धे देव्या सह युद्धकरणाय निशुम्बप्रयाणं नाम एकोनत्रिंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ त्रिंशोऽध्यायः। व्यास उवाच निशुम्बः निश्चयं कृत्वा मरणाय जयाय वा स उद्यमः सबलः शूरः रणे देवीम् उपाययौ तम् आजगाम शुम्भो अपि स्वबलेन समावृतः प्रेक्षकः अभूत् रणे राजा संग्राम रसपण्डितः गगने संस्थिता देवाः तद् अभ्रपटलावृताः दिदृक्षवः तु संग्रामे स इन्द्राः यक्षगणाः तथा निशुम्भः अथ रणे गत्वा धनुरादाय शार्ङ्गकं चकार शरवृष्टिं स भीषयन् जगदम्बिका मुञ्चन्तं शरजालानि निशुम्बं चण्डिकारणे वीक्ष्य आदाय धनुः श्रेष्ठं जगास सुस्वरं मुहुः उवाच कालिकां देवी पश्य मूर्खत्वं एतयोः मरणाय आगतौ काली मत्समीपम् इह अधुना दृष्ट्वा दैत्यवधं घोरं रक्तबीज अत्ययं तथा जय आशां कुरुतः तु एतौ मोहितौ मम मायया आशा बलवती हि एषा न जहाति नरं क्वचित् भग्नं हतबलं नष्टं गतपक्षं विचेतनम् आशापाशनिबद्धौ द्वौ युद्धाय समुपागतौ निगन्तव्यौ मया काली रणे शुम्भनिशुम्भकौ आसन्नमरणौ एतौ सम्प्राप्तौ देवमोहितौ पश्यतां सर्वदेवानां हनिष्यामि अहम् अद्यतौ। व्यास उवाच इत्युक्त्वा कालिकां चण्डी कर्णाकृष्ट शरोत्करैः चादयामास तरसा निशुम्भं पुरतस्थितं दानवः अपि शरां तस्याः चिच्छेद निशितैः शरैः तयोः परस्परं युद्धं बभूव अतिभयानकं केसरी केशजालानि दुन्वानः सैन्यसागरं गाहयामास बलवान् सरसिं वारणः यथा नखैः दन्तप्रहारैस्तु दानवान् पुरतः स्थितान् चकाद च विशीर्ण अङ्गान् गजान् इव मदोत्कटान् एवं विमत्यमाने तु सैन्ये केसरिना तदा अभ्यधावन् निशुम्भः अथ विकृष्टवरकार्मुकः अन्ये अपि क्रुद्धाः दैत्येन्द्राः देवीं हन्तुम् उपाययुः सन्दष्टदन्तरसनाः रक्तनेत्राः हि अनेकशः तत्र आजगाम तरसा शुम्भः सैन्यसमावृतः निगत्य कालिकां कोपात् गृहीतुं जगदम्बिकां तत्र आगत्य ददर्श आजौ अम्बिकां च पुरस्थितां रौद्ररसयुतां कान्तां शृङ्गाररससंयुतां तां वीक्ष्य विपुल अपाङ्गीं त्रैलोक्य वरसुन्दरीं सुरक्तनयनां रम्यां क्रोधरक्त ईक्षणां तथा विवाह इच्छां परित्यज्य जयाशां दूरतस्तदा मरणे निश्चयं कृत्वा तस्थौ आहितकार्मुकः तं तथा दानवं देवी स्मितपूर्वम् इदं वचः बवाशे शृण्वतां तेषां दैत्यानां रणमस्तके गच्छध्वं पामराः यूयं पातालं वा जल अर्णवं जीवित आशां स्थितां कृत्वा त्यक्त्वा अत्र एव आयुधानि च अथवा मत्शराघात हतप्राणाः रणाजिरे प्राप्य स्वर्गसुखं सर्वे क्रीडन्तु विगतज्वराः कातरत्वं च शूरत्वं न भवेत्येव
सर्वथा ददामि अभयदानं वै यान्तु सर्वे यथा सुखं। व्यास उवाच इति आकर्ण्य वचस्तस्याः निशुम्भः मदगर्वितः निशितं खड्गमादाय चर्म चैव अष्टचन्द्रकं धावमानस्तु तरसा असिना सिंहं मदोत्कटं जगान अतिबलात् मूर्धनि भ्रामयन् जगदम्बिकां। ततो देवी स्वगदया वञ्चयित्वा असीपातनं ताडयामास तं बाहोः मूले परशुना। तदा खड्गेन निगतः सोऽपि बाहुमूले महामदः संस्तभ्य वेदनां भूयः जगान चण्डिकां। तदा सापि घण्टास्वनं घोरं चकार भयदं नृणां पपौ पुनः पुनः पानं निशुम्भं हन्तुमिच्छति। एवं परस्परं युद्धं बभूव अतिभयप्रदं देवानां दानवानां च परस्पर जय ऐषिणां फल अदाः पक्षिणः क्रूराः सारमेयाश्च जम्बुकाः ननृतुश्च अतिसन्तुष्टाः ग्रद्राः कङ्काश्च वायसाः रणभूः भाति भूयिष्ठ पतित असुरवर्ष्मकैः रुधिर अस्राव संयुक्तैः गज अश्वदेहसङ्कुला। पतितान् दानवान् दृष्ट्वा निशुम्भः अतिरुषान्वितः प्राययौ चण्डिकां तूर्णं गदाम् आदाय दारुणां सिंहं जगान गदया मस्तके मदगर्वितः प्रहस्य च स्मितं कृत्वा पुनर्देवीम् अताडयत्। सापि तं कुपिता अतीव निशुम्भं पुरतस्थितं प्रहरन्तं समीक्ष्य अथ देवी वचनम् अब्रवीत्। देवी उवाच तिष्ठ मन्दमते तावत् यावत् खड्गम् इदं तव ग्रीवायां प्रेरयामि अस्माद् गन्तासि यमसाधनं। व्यास उवाच इत्युक्त्वा तरसा देवी कृपाणेन समाहिता चिच्छेदमस्तकं तस्य निशुम्भस्य। अथ चण्डिका सञ्छिन्नमस्तकः देव्या कबन्धः अतीव दारुणः बभ्राम च गदापाणिः त्रासयन् देवतागणान्। देवी तस्य शिरैः बाणैः चिच्छेद चरणौ करौ पपात उर्व्यां ततः पापी गत असुः पर्वतोपमः। तस्मिन् निपतिते दैत्ये निशुम्भे भीमविक्रमे हाहाकारः महान् आसीत्। तत्सैन्ये भयकम्पिते त्यक्त्वा आयुधानि सर्वाणि सैनिकाः शतज आप्लुताः जग्मुः बुम्बारवं सर्वे कुर्वाणाः राजमन्दिरं। तान् आगतान् सुसम्प्रेक्ष्य शुम्भः शत्रुनिषूदनः पप्रच्छ क्व निशुम्भः असौ कथं भग्नाः पलायिताः। तच्छ्रुत्वा वचनं राज्ञः ते प्रोचुः प्रणताः भृशं राजन्स्ते निगतः भ्राता शेते समरमूर्धनि तया निपातिताः शूराः ये च ते अपि अनुगाः। वयं त्वां कथितुं सर्वं वृत्तान्तं समुपागताः। निशुम्भः निगतः तत्र तया चण्डिकया अधुना न हि युद्धस्य कालो अद्य तव राजन् रणाङ्गणे देवकार्यं समुद्दिश्य कापि इयं परम अङ्गना हन्तुं दैत्यकुलं नूनं प्राप्ता इति परिचिन्तय। न एषा प्राकृतयोषा एव देवी शक्तिः अनुत्तमा अचिन्त्यचरिता क्वा अपि दुर्ज्ञेया देवतैः अपि नानारूपधरा अतीव माया मूलविशारदा विचित्रभूषणा देवी सर्व आयुधधरा शुभा गहना गूढचरिता कालरात्रिः इव अपारपारगा पूर्णा सर्वलक्षणसंयुता। अन्तरिक्षस्थिता देवाः तां स्तुवन्ति अकुतोभयाः देवकार्यं च कुर्वाणां श्रीदेवीं परम अद्भुतां। पलायनं परो धर्मः सर्वथा देहरक्षणं चर्चिते किल देहे अस्मिन् काले अस्मत् सुखतां गते। संग्रामे विजयः राजन् भविता तेन संशयः कालः करोति बलिनं समये निर्बलं क्वचित् तं पुनः स बलं कृत्वा जयाय उपददाति च हि दातारं याचकं कालः करोति समये क्वचित् भिक्षुकं धनदातारं करोति समयान्तरे। विष्णुः कालवशे नूनं ब्रह्मा वा पार्वतीपतिः इन्द्राद्याः निर्जराः सर्वे काल एव प्रभुः स्वयं। तस्मात् कालं प्रतीक्षस्व विपरीतं तव अधुना सम्मुखः देवतानां च दैत्यानां नाशहेतुकः एक च गतिः नास्ति एक एव च गतिः नास्ति कालस्य किल भूपते नानारूपधरा अपि अस्ति ज्ञातव्यं तस्य चेष्टितं कदाचित् सम्भवः नृणां कदाचित् प्रलयः तदा उत्पत्तिहेतुः कालः अन्यः क्षयहेतुः तथा अपरः प्रत्यक्षं ते प्रमहाराज देवाः सर्वे वासवाः करदाः ते कृताः पूर्वं कालेन सम्मुखेन च
तेन एव विमुखेन अद्य बलिनः अबलया असुराः निगता नितरां कालः करोति च शुम्भ अशुभं नैव अत्र कारणं काळी नैव देवाः सनातनाः यथा ते रोचते राजन् तथा कुरु विमृश्य च कालो अयं न अत्र हेतुः ते दानवानां यथा तथा पुनः त्वद् अग्रतः गतः शक्रः भग्नः संख्ये निरायुधः तथा विष्णुः तथा रुद्रः वरुणः धनदः यमः तथा त्वमपि राजेन्द्र वीक्ष्य कालवशं जगत् पातालं गच्छ तरसा जीवन् भद्रम् अवाप्स्यसि मृते त्वयि महाराज शत्रवः ते मुदान्विताः मङ्गलानि प्रगायन्तः विचरिष्यन्ति सर्वतः इति श्रीमद्देवी भागवते महापुराणे 18सहस्रं संहितायां पञ्चमस्कन्धे युद्धात् प्रत्यागतानां रक्षसां शुम्भाय वार्तावर्णनं नाम 30 सर्वं जगदम्बार्पणमस्तु।